भक्तप्रवरो ह्यः श्रीमदानन्दतीर्थाख्यगुरुस्तञ्चनमाम्यहम् वेदे रामायणे चैव पुराणे भारते तथा आदावन्ते च मध्ये च विष्णुः सर्वत्र गीयते रमापतिं पूर्णगुणं मुकुन्दं व्यासं च विज्ञानसहस्रभानुं पूर्णप्रबोधं च सुरत्वदीपं रमाद्गुरुंश्च प्रणमामि मूर्ध्ना सर्वाभ्यस्तत्परिवृताभ्यो नमः सर्वाभ्यो मातृकादेवताभ्यो नमः पृथिव्याः कूर्मो देवता आसनशुद्ध्यर्थे जपे विनियोगः ॐ प्रत्युत्पयाद्वालोका देवी त्वं विष्णुनादिता त्वं च धारय मां देवी पवित्रं पुरुषासनम् अपसर्पणत्यस्य मन्त्रस्य वामदेव ऋषिः तस्मिन्नः सस्यो देवता समस्तभूतोच्चारणे विनियोगः अपसर्पन्तु ते नूर्कळಲ್ಲಿ ಎರಡು अपसर्पन्तु ते भूत अपसर्पन्तु ते भूत ये भूता विघ्नकर्तारः नश्यन्तु शिवाज्ञया भूतप्रेतपिशाचाये ये च